ॐ श्रीमात्रे नमः। आनन्दसागरस्तवम्। विज्ञापनार्हविरलावसरानवाप्त्या मन्दोद्यमे मयि दवीयसि विश्वमातुः। अव्याजभूतकरुणापवनापविद्धानि अन्तस्मराम्यहमपाङ्गतरङ्गितानि। आवेद्यतामविदितं किमथाप्यनुक्तं वक्तव्यमान्तररुजोपशमायनालम् इत्यर्थ्यसे किमपि तच्छ्रवणे निधातुं मातः प्रसीद मलयध्वजपाण्ड्यकन्ये। आक्रन्दितं रुदितमाहतमानने वा कस्यार्द्रमस्तु हृदयं किमतः फलं वा यस्या मनो द्रवति या जगतां स्वतन्त्रा तस्यास्तवाम्बपुरतः कथयामि खेदम्। पर्याकुले मनसि वाचि परिस्खलन्त्याम् आवर्तगर्त इव चक्षुषि घूर्णमाने कस्तेऽभिधास्यति शिवे ममतामवस्थां काले दयस्व कथयामि तवाधुनैव। भक्तिं करोतु नितरां सुरजातिमात्रे ग्रामीणजन्तुरिव पौरजनेषु लोकः। अन्यत्र देवि भवदीयपदारविन्दात् आकृष्यमाणमपि मे हृदयं न याति। अङ्गीकुरु त्वमवधीरय वावयं तु दासास्तवेति वचसैव जयेम लोकान्। एतावतैव सुकरो ननु विश्वमातः उद्दण्डदण्डधरकिङ्करमौलिभङ्गः। वेदान्तवाक्यजनितं विमलं विचारैः आसाद्य बोधमनुचिन्तनतोपरोक्षम् मुक्तिं व्रजन्ति मनुजा इति सूक्तिमाद्याम् आलम्ब्य कस्तरितुमर्हति शैलकन्ये। एकैकवेदविषयाः कति नाम शाखाः तासां शिरांसि कति नाम पृथग्विधानि। अर्थावबोधविधुरोऽक्षरलाभ एव केषां नृणां कतिभिरस्तु शरीरबन्धैः। न्यायाः परस्परविभिन्नदिशः सहस्रम् उच्चावचानि च भवन्त्युपबृंहणानि। एवं स्थिते गिरिसुते निगमोपलानां तात्पर्यसारमवधारयितुं क्षमः कः। अस्त्वक्षरग्रहविधिर्जनुषां सहस्रैः आपाततो भवतु नाम ततोऽर्थबोधः। दुर्वादिकल्पितविकल्पतरङ्गसान्द्रान् दुष्पूर्वपक्षजलधीन् कथमुत्तरेयुः। ब्रह्मेति शक्तिरिति बन्धविमोचनीति मायामयीति मदनान्तकवल्लभेति सप्ताष्टशब्दपरिवर्तनमात्र एव सामर्थ्यमावहति शास्त्रपरिश्रमोऽयम्। तस्मै प्रसीदसि गिरीन्द्रसुते य इत्थं सम्पादयेत शणकैरपरोक्षबोधम्। यस्मै प्रसीदसि स च क्षमतेव बोधुम् इत्थं परस्परसमाश्रयमेतदास्ते। आकर्णय त्वमिममभ्युपगम्य वादं जानातु कोऽपि यदि वा हृदयं श्रुतीनां तस्याप्यसङ्ख्यभवबन्धशतार्जितोऽयं द्वैतब्रह्मो गलतु जन्मशतैः कियद्भिः। काले महत्यनवधावपतन् कदापि क्वाप्यन्तिमे जनुषि कोऽपि गतिं लभेत। इत्थं समर्थ्य न विधिः परमागमानां पर्यायसूक्तिविधया नयनं न्यनर्थे। एकापवर्गसमये जगतोपवर्गः सर्वापवर्गसमये पुनरस्तशङ्कः। ईदृग्विधं कमपि पक्षमिहावलम्ब्य स्थातुं सुखं क्षममनेन पथा प्रवृत्तैः। अभ्यस्य वेदमवधार्य च पूर्वतन्त्रम् आलक्ष्य शिष्टचरितानि पृथग्विधानि। अध्यापनादिभिरवाप्य धनं च भूरि कर्माणि मातरलसाः कथमाचरेयुः। आयस्य तावदपि कर्म करोतु कश्चित् तेनापि मातरधिकं किमिवानुभाव्यम्। आस्ते सुखं य इह भारतवर्षसीमनि आस्ते स किञ्चिदित उत्तरतोपसृत्य। कर्म त्यजेम यदि नूनमधः पतेम यद्याचरेम न कदापि भवं तरेम। कर्म त्यजेदिति चरेदिति च प्रवृत्ताः भावेन केन निगमा इति न प्रतीमः। कर्मण्यकर्म विधिरेष यदाचरन्ति कर्माणि तत्तदनुबन्धजिहासयेति। सत्यं तथाप्यभिनवो भविता न बन्धः प्राचीनबन्धहरणे क इवाभ्युपायः। प्रारब्धकर्म कियदारभते कियद्वा प्रारप्स्यते कियदिदं कैवावधत्तां। कालः कियानिव मया प्रतिपालनीयः यस्य क्षणार्धमपि कल्पशतत्वमेति। पुंसः क्षणार्धमति संसरणाक्षमस्य साङ्ख्यादयः सरणयो न विशन्ति कर्णम्। सङ्ख्याय गाङ्गसि कथाः सकलाश्च सूक्ष्मा भुङ्क्ष्वेति वागिव महाक्षुधयार्धितस्य। भक्तिस्तु का यदि भवेद्रतिभावभेदः तत्केवलान्वयितया विफलैव भक्तिः। प्रीतिस्त्वयि त्रिजगदात्मनि कस्य नास्ति स्वात्मद्रुहो न खलु सन्ति जनास्त्रिलोक्याम्। आत्मा समस्तजगतां भवतीत सम्यक् विज्ञाय यद्वितनुते त्वयि भावबन्धं। सा भक्तिरित्यभिमतं यदि सिद्धिमिष्टं व्यर्थं विशेषमलमस्तु विशेषणं नः। स्वात्मेतरत्वमवधार्य परत्वबुद्ध्या यत्प्रीयते गुरुजनेष्विव सैव भक्तिः। स्यादेतदेव मियमेव तु मे जिहास्या द्वैतभ्रमात् किमधिकं भवबन्धमूलम्। सेवैव भक्तिरिति कर्मपथप्रवेशः सेव्यप्रसादफलका किल कर्मसेवा। ध्यानप्रवाह इति चेच्छ्रवणा तृतीयः प्रागेव मातरयमाकलितोऽभ्युपायः। अत्रैव दास्यसि विमुक्तिमथापि याचे मातः शरीरपतनं मणिकर्णिकायाम्। अस्तु स्वकृत्यमनुकम्पनमीश्वराणां दासस्य कर्म करतैव तथा स्वकृत्यम्। सद्यो भवे सुकृतिनाम् उपदेशलाभः पापात्मनां बहुतिथे समये व्यतीते। इत्यादिभिः किल पुराणवचोभिरम्ब वाराणसीमपि न याचितुमुत्सुकोऽस्मि। आक्रान्तमन्तररिभिर्मदमत्सराद्यैः गात्रं वलीपलितरोगशतानुविद्धं दारैः सुतैश्च गृहमावृतमुत्तमर्णैः मातः कथं भवतु मे मनसः प्रसादः। धन्याः खति त्रिभुवने परमोपभाग्यं संसारमेव परमेश्वरि भावयन्तः आभासरूपमवबोधमिमं समेत्य क्लिश्ये कियत् कियदहं त्वमुना भवेन। का संस्कृतिः किमपचारनिबन्धनेयं कीदृग्विधस्य तव किं क्षतमेतयेति प्रश्ने तु नास्मि कुशलः प्रतिवक्तुमेव खेदस्तु मे जननि कोऽप्ययमेवमास्ते। एवं गतस्य मम सम्प्रतमेतदर्हम् अत्रैदमौपयिकमित्थमिदं च साध्यम् अस्मिन् प्रमाणमिदमित्यपि बोधुमम्ब शक्तिर्न मे भुवनसाक्षिणि किं करोमि। न ज्ञायते मम हितं नितारमुपार्यः दीनोऽस्मि देवि समयाचरणाक्षमोऽस्मि तत्त्वामनन्यशरणः शरणं प्रपद्ये मीनाक्षि विश्वजननीं जननीं ममैव। किञ्चिन्मया श्रुतिषु किञ्चिदिवागमेषु शास्त्रेषु किञ्चिदुपदेशपथेषु किञ्चित् आघ्रातमस्ति यदतो भवतीं वरीतुं गोप्त्रीति काचिदुदपद्यत बुद्धिरेषा। ब्रह्मैवमेवमहमेष तदास्युपाय इत्यागमर्थविधुराः प्रथमे दयार्हाः त्वद्रक्षकत्वगुणमात्रविदो द्वितीया इत्यर्थ्ये सदधिकारनिरूपणाय। मातः करोषि ममतां मयि यावदीशत् तावद्यते मम ततः किमिवास्ति साध्यम् मामित्थमित्थमुपयुङ्क्ष्व न विस्मरेति किं स्वामिनं त्वरयते क्वचन स्वभृत्यः। त्याज्यं त्यजानि विहितं च समाचराणि नित्येषु शक्तिमनुरुध्यहु वर्तितव्यम् तद्बुद्धिशक्तिमनुरुध्य न कार्यशक्तिम् इत्येतदेव तु शिवे विनिवेदयामि। आत्मैव भार इति तं त्वयि यो निधत्ते सोऽङ्कानि कानि कलयत्वलसः प्रपतेः विश्वस्य साक्षिणि विलक्षणलक्षणाया विस्रम्भसम्पदियमेव समस्तमङ्गम्। त्वत्प्रेरणेन मिषतः श्वसतोऽपि मातः प्रामादिकेऽपि सति कर्मणि मे न दोषः मात्रैव दत्तमशनं ग्रसतः सुतस्य को नाम वक्ष्यति शिशोरति भुक्तिदोषम्। मुक्तिं सिषाधयिषतां निजयैव बुद्ध्या प्रारब्धकर्म भवतु प्रतिबन्धहेतुः त्वामेव साधनतयापि समाश्रितानां तुल्यं तदम्ब यदि कस्तव वीरवादः। प्रारब्धकर्म गिरिजे भवदाश्रितानाम् अन्यत्र सङ्क्रमयनाशयवासमूलं मर्त्याश्वकल्वपि विषं वपुषि प्रसक्तं सङ्क्रामयन्ति परतोऽपि च नाशयन्ति। त्वद्दर्शनश्रवणवन्दनचिन्तनादिषु अक्षाणि देवि विनियुज्य यथाधिकारं रक्षेत्यसङ्ख्यभवसम्भृतयैव मैत्र्या रुन्ध्यां यदि स्थिरममून्यधुनैव न स्युः। त्रातव्य एष इति चेत् करुणामयी स्यात् त्रायस्व किं सुकृतदुष्कृतचिन्तया मे। कर्तुं जगति रयितुं च विशृङ्खलायाः कर्मानुरोध इति कं प्रतिवाञ्छनेयम्। त्वय्यर्पितं प्रथममप्पययज्वनैव स्वात्मार्पणं विदधता स्वकुलं समस्तं। का त्वं महेशि कुलदा समुपेक्षितुं मां को वानुपासितुमहं कुलदेवतां त्वाम्। मौढ्यादहं शरणयामि सुरान्तरं चेत् किं तावता स्वमपि तस्य भवामि मातः। अज्ञानतः परगृहं प्रविशन् परस्य स्वत्वं प्रयास्यति पशुः किमु राजकीयः। आधाय मूर्धनि वृथैव भरं महान्तं मूर्खा निमज्जत कथं भवसागरेऽस्मिन्। विन्यस्य भारमखिलं पदयोर्जनन्या विस्रब्धमुत्तरतपल्वलतुल्यमेनम्। क्वेदं पतिष्यति वपुः क्व ततोऽनुगम्यं को दण्डयिष्यति कियन्तमनेहसं वा। किं तस्य सन्तरणसाधनमित्यनन्ता चिन्ता स्थिता त्वयि शनैरवतारिता सा। ज्ञानं दिशेयमुत तेन विनोधरेयं प्रारब्धमप्यपलपेयमुतानुरुन्ध्याम्। इत्थं सकृत्प्रपदनैकवशं वदाया मातुर्मयि प्रववृते महतीय चिन्ता। एतज्जडा जडविवेचनमेतदेव क्षित्यादितत्त्वपरिशोधनकौशलञ्च ज्ञानञ्च शैवमिदमागमकोटिलभ्यं मातुर्युदङ्घ्रियुगले निहितो मयात्मा। षट्त्रिंशदावरणमध्यजुषि त्वदङ्घ्रौ हालास्यनाथदयिते निहितो मयात्मा। भूभूतलत्रिदिववर्तिषु कः क्षमेत तच्चक्षुषापि निभृतेन निरीक्षितुं माम्। बन्धं हरिष्यसि सुखं वतरिष्यसीति निश्चप्रचं निखिलमम्ब तदास्त एव। सम्प्रत्यहं त्वयि निधाय भरं समस्तं यन्निर्वृणोमि किमितोऽपि ममापवर्गे। काश्यां निपातय वपुष्वपचालये वा स्वर्गं नय त्वमपवर्गमधोगतिं वा। अद्यैव वा कुरु दयां पुनरायतौ वा कः सम्भ्रमो मम धने धनिनः प्रमाणम्। नाहं सहे तव कथाश्रवणान्तरायं नाहं सहे तव पदार्चनविच्युतिं वा। मोक्षं दिशैतदविरुद्धमिदन्न चेत् स्यात् नैवास्तु मातरपवर्गमहोपसर्गः। आचूडमाचरणमम्ब तवानुवारम् अन्तःस्मरन् भुवनमङ्गलमङ्गमङ्गम्। आनन्दसागरतरङ्गपरम्पराभिः आन्दोलितो न गणयामि गतान्यहानि। पाषाणतोऽपि कठिने शिरसि श्रुतीनां प्रायः परिक्रमवशादिव पाटलाभम्। अम्भस्मरेयममृतार्णवमाथलब्ध हय्यङ्गवीनसुकुमारमिदं पदन्ते। ये नाम सन्ति कदिचिद्गुरवस्त्रिलोक्यां तेषामपि स्वयमुपेतवता गुरुत्वं। पादेन मूर्ध्नि विधृतेन वयं तवाम्ब संसारसागरमिमं सुखमुत्तरामः। साधारणे स्मरजये निखिलाक्षि साध्ये भागी शिवो भजतु नाम यशः समग्रं। वामाङ्घ्रिमात्रकलिते जननि त्वदीये का वा प्रसक्तिरपि कालजये पुरारेः। स्यात् कोमलं यदि मनो मम विश्वमातः तत्पादयोर्मृदुलयोस्तव पादुकास्तु। स्यात् कर्कशं यदि करग्रहणे पुरारेः अश्मादिरोहणविधौ भवतोपयोगः। प्रस्निग्धमुग्धरुचिपादतले भवत्या लग्नं दृढं यदिह मे हृदयारविन्दम्। एषैव साग्रभुवनद्विषतीपतित्व साम्राज्यसूचनकरी तव पद्मरेखा। अप्राकृती मृदुलतामविचिन्त्य किञ्चित् आलम्बितासि पदयोः सुदृढं मया यत्। तन्मे भवार्णवनिमज्जनकातरस्य मातः क्षमस्व मधुरेश्वरि बालकृत्यम्। यत्रानमन् पशुपतिः प्रणयापराध्ये मन्धं किल स्पृशति चन्द्रकलाञ्चलेन। पुष्पार्चनेऽपि मृदितं पदयोर्युगं तत् मातस्तु दन्ति न कथं परुषा गिरो मे। अव्याजसुन्दरमनुत्तरमप्रमेयम् अप्राकृतं परममङ्गलमङ्घ्रिपद्मं सन्दर्शनयेदपि सकृद्भवती दयार्द्रा द्रष्टास्मि केन तदहं तु विलोचनेन। दिव्यादृशोऽपि दिविषद्ग्रहणोचितानि वस्तूनि काममवधारयितुं क्षमन्ते। त्वन्मात्रवेद्य विभवे तव रूपधेये त्वद्भाव एव शरणं परिशेषितो नः। अस्मिन् महत्यनवधौ किल कालचक्रे धन्यास्तु ये कतिपये शुकयोगिमुख्याः। लीनास्त्वदङ्घ्रियुगले परिशुद्धसत्त्वाः तानात्मनस्तव नखानवधारयामः। आशैशवान् ममतया कलितस्त्वयासौ आनृण्यमम्ब तव लब्धुमना मृगाङ्कः। स्वात्मानमेव नियतं बहुधा विभज्य त्वत्पादयोर्विनिदधे नखरापदेशात्। नान्तः प्रवेशमयते किमपि श्रुतं मे नास्तिक्यवादशिलया प्रतिरुध्यमानं। तत्पातयां यहमिमां महतीमधस्तात् पादोदकेन कियता परदेवतायाः। सन्नाहिभिर्यमभटैः परिवार्यमाणे मय्यर्भके करुणया स्वयमापतन्त्याः। आकर्णयेयमपि नाम विरामकाले मातस्तवाङ्घ्रिमणिनूपुरसिञ्चितानि। ब्रह्मेश केशवमुखैर्बहुभिः कुमारैः पर्यायतः परिगृहीतविमुक्तदेशम्। उत्सङ्गमम्ब तव दास्यसि मे कदा त्वं मातृप्रियं किल जडं सुतमामनन्ति। ऊरौ शिरस्तव निवेश्य दयावितीर्ण संव्यानपल्लवसमीरविनीतखेदम्। अत्रैव जन्मनि विभोः परमोपदेशम् आकर्णयेयमपि किं मणिकर्णिकायाम्। काञ्चीगुणघ्रथित काञ्चनचेलदृश्य चण्डातकांशुकविभापरभागशोभी। पर्यङ्कमण्डलपरिष्करणं पुरारेः ध्यायामि ते विपुलमम्बनितम्बबिम्बम्। गर्भे निवेश्य भुवनानि चतुर्दशापि संरक्षितुं कलितनिश्चितया भवत्या प्राकारमेव रचितं परितोऽपि नूनम् ऊहे सुवर्णमयमेदुरपट्टबन्धम्। मुत्ताश्च खल्वपि यदि त्रिपुरे भवत्याः स्तन्याशया स्तनतटं न परित्यजन्ति अस्माकमुद्भटभवज्वरतापितानाम् आद्रीभवन्तु वदनानि कुतो न हेतोः। नष्टोपलब्धमधिगत्य शिशुं चिरान्मां वात्सल्यविधृतहृदः परदेवतायाः क्लिद्यत्पयोधरविनिःसृतदुग्धबिन्दु निष्यन्दपङ्क्तिरिव दीव्यतिहारयष्टिः। यत्तद्धनुर्जनमनोमयमैक्षवं ते तस्यास्तु देवि हृदयं मम मूलदेशः। चापाधिरोपणविधौ चरणाञ्चलेन सम्भाव्यते किल समाक्रमणं कदाचित्। आस्थाय दारुणतरं कमपि स्वभावम् अत्यन्तदुष्कृतकृतामपि शिक्षणाय गृह्णासि सायकपदे कुसुमान्यमूनि मातः महती किल रूक्षतेयम्। पाशं सृणिं च करयोस्तव भावयन्तः संस्तम्भयन्ति वशयन्ति च सर्वलोकान्। चापं शरं च सकृदम्ब तव स्मरन्तो भूपालतां दधति भोगपथावतीर्णाः। पाशाङ्कुशौ तव करे परिचिन्त्य राग द्वेषौ जयन्ति परमार्थविदस्तु धन्याः। एकत्र चापमितरत्र शरं च मत्वा व्यावर्तयन्ति हृदयं विषयान्धकूपात्। उत्क्रान्तमान्तरमिदं करणं जनानाम् अप्येति चन्द्रमिति श्रुतयो वदन्ति। आस्तामिदं मम तु देवि मनोधुनैव लीनं दृढं वदन चन्द्रमसि त्वदीये। विद्यात्मनो जननि तावकदन्तपङ्क्तेः वैमल्यमीदृगिति वर्णयितुं क्षमः कः। तत्सम्भवा यदमला वचसां सवित्री तन्मूलकं कवियशोऽपि ततस्तरां यत्। स्वच्छापि ते वहति यत्किल दन्तपङ्क्तिः स्वच्छन्दनिर्दलितदाडिमबीजशोभां तन्मे रजो व्यतिकराधिकपाटलिम्नि चित्ते परं परिचयादिति चिन्तयामि। अर्धं जितत्रिपुरमम्ब तव स्मितं चेत् अर्धान्तरेण च तथा भवितव्यमेव। तच्चिन्तये जननि कारणसूक्ष्मरूप स्थूलात्मकत्रिपुरशान्तिकृते स्मितं ते। मत्क्लेशदर्शनपरिद्रवदन्तरङ्ग हैयङ्गवीनपरिवाहनिभं जनन्याः अन्तस्तमोपहमनुस्मरतां जनानां मन्दस्मितं भुवनमङ्गलमस्तु भूत्यै। सांसिद्धिकाननसरोरुहदिव्यगन्ध सान्द्रीकृतेन्दुशकला कलिताधिवासं ताम्बूलसारमखिलागमबोधसारम् आतर्विधेहि मम वक्त्रकलाचिकायाम्। नासामणेस्तव शिवे चिरसंस्तवेन प्रत्याहृते मनसि भाति तपोधनानाम्। अज्ञानसन्ततिनिशात्ययसूचनार्थम् आविर्भवन्त्यसुरदेशिकतारकेव। ताम्बूलगर्भपरिफुल्लकपोललक्ष्य ताटङ्कमौक्तिकमणिप्रतिबिम्बदम्भात् अस्तद्वयव्यतिकरामलसत्त्वमाद्यं वर्णं बिभर्ति जठरे तव वक्त्रबिम्बम्। दत्ते श्रियं बहुविधां कुशलानि दत्ते दत्ते पदं सुरपदेरपि लीलयैव। ईदृग्विधाम्ब तव दृष्टिरितोऽधिका वा नाद्यापि कर्णमतिवर्तितुमीश्वरीयम्। पाषाणकूटकठिने जनदुर्विगाहे व्यर्थं महत्युपनिषद्विपिने प्रवृत्ता सेव्येत केन तव लोचनचन्द्रिकेयं येनां निपातय सकृन्मयि तप्यमाने। कामं शिवेन शमितं पुनरुज्जगार दृष्टिस्तवेति किमियं जननी स्तुतिस्ते। लीलाप्रसूतपुरुषार्थचतुष्ट्ययायाः तस्याः परन्तु स भवत्यवयुत्यवादः। सोमो जगज्जनयितेति यदाह वेदो नेदं लता परमिति भ्रमितव्यमार्यैः। यशैव वामतनुवर्ति भवदृगात्मा चन्द्रो जगत्सृजति तत्पर एष वादः। सूच्यग्रवद्वसुमतीमनुवच्छ मेरुं दृष्टिर्यदम्ब तव पश्यति दानशौण्डा। दृष्टास्त्वया वयमपीह ततः स्मरामो वेशन्तमेव भवसागरमुत्तरङ्गम्। वाणीनिकेतनतया घनसारगौराः तल्हारकेसररुचः कमलानुषङ्गात्। मातर्जयन्ति शरणागतलोकचेतो मालिन्यमार्जनवशादसिताः कटाक्षाः। आकर्णमुल्लसति मातरपाङ्गदेशे कालाञ्जनेन घटिता तव भाति रेखा। शैवालपङ्क्तिरिव सन्ततनिर्जिहान कारुण्यपूरपदवी कलितानुबन्धा। विश्वं सृजत्यवति हन्ति च यः कटाक्षौ विश्वस्य तां कथमसौ चपलस्वभावः। एषोऽपि यामनुसरल्लभते यशांसि तामेव विश्वसिमि देवि तवानुकम्पाम्। अर्धं कलङ्करहिता करुणैव शम्भोः अर्धं गुणास्तदितरे सकला समेताः। इत्यम्ब सम्प्रति किल स्फुरितं रहस्यं सम्पश्यतो मम भवन्मयमैषमर्धम्। अम्भभ्रुवोस्तव विचेष्टितमप्रमत्तं सम्पश्यतां निज निजार्थनिदेशहेतोः। तन्मूलदेशनिहिता निभृता सुराणां दृष्टिः प्रयाति मृगनाभिविशेषकत्वम्। सारं कणं कणमघर्मरुचां सहस्रात् सङ्गृह्य निर्मितमिदं तव वक्त्रबिम्बं। तावत् सुधाकरकलङ्ककुलानि पश्चात् अन्यत्र देवि निहितानि कचापदेशात्। विन्यस्तमिन्द्रमणिकन्दलसुन्दरेषु केशेषु ते स्फटिकनिर्मलमिन्दुखण्डम्। आधारसङ्गतिवशादसितायमानम् इन्दीवरच्छदवतं सदशां बिभर्ति। चिन्तामणेस्त्रिभुवनेश्वरि कौस्तुभश्च ख्यातौ मणि तव गृहाङ्गणकुट्टिमस्थौ। किं रत्नमन्यदुपलभ्य किरीटकोटिं वाचस्पति प्रभृतयस्तव वर्णयन्तु। प्रादुर्भवत्तरणिबिम्बशतारुणानि पर्याप्तशीतकिरणायुतशीतलानि शृङ्गारसारपरिवाहमयानि मातः अङ्गानि केऽपि चरमे जनुषि स्मरन्ति। प्रत्यग्रकुङ्कुमरसाकलिताङ्गरागं प्रत्यङ्गदत्तमणिभूषणजालरम्यं ताम्बूलपूरितमुखं तरुणेन्दुचूडं सर्वारुणं किमपि वस्तु ममाविरस्तु। अर्धं श्रियस्त्रिभुवने सचराचरेऽस्मिन् अर्धं पुमांस इति दर्शयितुं भवत्या स्त्रीपुंसलक्षणमिदं वपुराधृतं यत् तेनासि देवि विदिता त्रिजगच्छरीरा। निर्मासि संहरसि निर्वहसि त्रिलोकीं वृत्तान्तमेतमपि वेति न वा महेशः तस्येश्वरस्य गिरिजे तव साहचर्यात् जातश्रुतेष्वपि जगज्जनकत्ववादः। सत्तास्य खण्डसुखसंविदसि त्रिलोकी सर्गस्थितिप्रतिहतिष्वपि निर्व्यपेक्षा त्वामन्तरेण शिव इत्यवशिष्यते किम् अर्धं शिवस्य भवतीत्यनभिज्ञवादः। नास्मिन् रविस्तपति नात्र विवाति वातो नास्य प्रवृत्तिमपि वेद जगत्समस्तम् अन्तःपुरं तदिदमीदृशमन्तकारेः अस्मादृशासु सुखमत्र चरन्ति बालाः। त्वत्सन्निधानरहितो मम मास्तु देशः त्वत्तत्त्वबोधरहिता मम मास्तु विद्या त्वत्पादभक्तिरहितो मम मास्तु वंशः त्वच्छिन्तया विरहितं मम मास्तु चायुः। त्वं देवि यादृगसि तादृगसि त्वमीदृक् एवेति वक्तुमपि बोधुमपि क्षमः कः। मामेव तावदविदन्नतिपामरोऽहं मातस्तुतिं त्वयि समर्पयितुं विलज्जे। काचित् कृता कृतिरिति त्वयि सार्पितेति कापि प्रमोदकणिका न ममान्तरङ्गे मौढ्यं मदीयमिह यद्विदितं ममैव किं त्वं विश्वसिमि दीनशरण्यतां ते। कालानपास्य विषुवायनसङ्क्रमादीन् अस्तङ्गते हिमकरे च दिवाकरे च अम्बस्मरेयमपि ते चरणारविन्दम् आनन्दलक्षणमपास्तसमस्तभेदम्। चतुरध्यायीरूपं कलहंसव्यञ्जनं जगन्मातुः अपरब्रह्ममयं वपुरन्तः शशिकण्ठमण्डनमुपासे। चतुरध्यायीरूपं कलहंसव्यञ्जनं जगन्मातुः अपरब्रह्ममयं वपुरन्तः शशिखण्डमण्डनमुपासे। इति श्रीनीलकण्ठदीक्षितविरचितः श्री आनन्दसागरस्तवं सम्पूर्णम्। ॐ श्रीमात्रे नमः।